गं गणपतये नमः। श्रीविष्णुसहस्रनामस्तोत्रम्। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्यः परस्सतं विघ्नं निघ्नन्ति सततं विश्वक्षेण तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वसिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदेकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ओम नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवनमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मग्नं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेरर्चे नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे। यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते। विष्णोर्नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदवासो महामुनिः छन्दो अनुष्टुप् तथा देवो भगवान् देवकीशः अमृतासुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिशामाहृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुर्जिष्णु महाविष्णु प्रभविष्णु महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमं। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषि अनुष्टुप्छन्दः। श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकीनन्दनः सृष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः। शङ्खभ्रूनन्दकी चक्रिति कीलकं सारं धन्वा गदाधरम् इत्यस्त्रं रथाङ्गपाणिरक्षोभ्यम् इति नेत्रं त्रिशामासामगस्सामेति कवचम् आनन्दं परमेति योनिः ऋतुसुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूपेति ध्यानं। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः करन्यासः। ओं विश्वं विष्णुर्वषट्कारः इति अङ्गुष्ठाभ्यां नमः। ओं अमृतांशुद्भवो भानु इति तर्जनीभ्यां नमः। ओं ब्रह्मण्यो ब्रह्मकृद्ब्रह्म इति मध्यमाभ्यां नमः। ओं सुवर्णबिन्दुरक्षोभ्यः इति अनामिकाभ्यां नमः। ओं निमिषो निमिषः स्रग्वी इति कनिष्ठिकाभ्यां नमः। ओं रथाङ्गपाणिरक्षोभ्यः इति करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। ओं विश्वं विष्णुर्वषट्कारः इति ज्ञानाय हृदयाय नमः। ओं अमृतांशुद्भवो भानु इति ऐश्वर्याय शीर्षे स्वाहा।
ओम ब्रह्मण्यो ब्रह्मकृत ब्रह्म इति सक्ते शिखाये वषट् ओम सुवर्णबिन्दुरक्षोभ्यः इति बलाय कवचाय हुम् ओम निमिषो निमिषः सरग्वी इति नेत्रत्रयाय वषट् ओम रथाङ्गपाणिरक्षोभ्यः इति वीर्याय अस्त्राय फट् ओम सर्वप्रहरणायुध ओम नम इति दिग्बन्धः ध्यानं क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत् सेकते मौक्तिकानां माला क्लुप्तासनस्थ स्फटिकमणिर्निभेर्मौक्तिकेर्मण्डिताङ्गः शुभ्रेरभ्रेरदभ्रे रूपरी विरचितेर्मुक्तिपीयूषवर्षे रानन्दिनः पुनियादरी नलिन गदान्शङ्खपाणिर्मुकुन्दः भूपादो यस्य नाभिर्वियदसुरनीलश्चन्द्रसूर्या च नेत्रे कर्णावासा शिरोध्योर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्त यस्य विश्वं सुरनरखगगो भोग गन्धर्वदैत्येः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथं मेघश्यामपीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोग्दासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुर्वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय बुभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटिकुण्डलं सपित्तवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णु शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रहे। ॐ श्रीविष्णुसहस्र पूर्वपीठिका हरिः ओं विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूत्कृद्भुद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतार्दिनिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्पराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दन प्रभूतस्त्रीककुब्धामं पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेघावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतघ्नः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शन अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युत वृषाकपीरमेयात्मा सर्वयोग विनिश्रुतः वशुर्वशुमना सत्य समात्मा संमित समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिस्रवः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वान् विश्वक्षेणो जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रष्टः चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः अतीन्द्रसङ्ग्रहः सर्गो धुतात्मा नियमो यमः वेद्यो वेद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्ति
शक्तिर्महाद्युतिः अनिर्देश्य वपु श्रीमान् अमेयात्मा महादिदृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गति अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पति मरीचिर्दमनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदक्षिणः सन्धाता सन्धिमान् स्थिरः अजो दुर्मशरणशास्ता विश्रुतात्मा सुरारिहा गुरुर्गुरुत्तमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्विवाचस्पतिरुदारधिः अग्रणीर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहसंवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जनो नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धिसाधनः वृषाहि वृषभो विष्णुवृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसु नेकरूपो बहुद्रूप सिपिविष्टः प्रकाशनः ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः बृहद् रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रासुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मः पराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामपदः प्रभुः युगादिगद्दुगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रचितनन्तजित् इष्टो विशिष्टशिष्टेशः शिखण्डी नहुसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहु महिर्धरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपाम्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः सुरसौरी जनेश्वरः अनुकूलः सतावर्तः पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्दिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सरभो भीमः समयग्नो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवानः समिन्तिजयः वीक्षरोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टपुष्टः सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुसुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुर्प्रमाणं बीजमव्ययम् अर्थोनर्थो महाक्रोधो महाभोगो महाधनः अनिर्वीणस्थविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमः श्याम समीहनः यज्ञयुज्यो महेज्यस सत्क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रत सुमुख सूक्ष्म सुघोष सुखद सुहृत् मनोहरोजितक्रोधो वीरबाहु विदारणः स्वापनस्ववशो व्यापी नैकात्मानेककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकुद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशो सुविधाता कृतलक्षणः गभस्तिनेमि सत्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्तः ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुजित् पुरुषोत्तमः विनयो जय सत्यसंगो दासरः सात्वतां पतिः जीवो विनीता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महारः स्वाभाव्योजिता मित्र प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्म त्रिविक्रमः महर्षि कपिलाचार्य कृतघ्नो मेदिनीपतिः त्रिपदश्रीदशाध्यक्षो महाशृङ्ग कृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधरः वेद्यास्वाङ्गोचितः कृष्णो द्रदशङ्कर्षणोचितः वर्णो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमालिहरायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशु दारुणो द्रविणप्रदः द्विस्पृक्दर्वशग्व्यासो वाचस्पतिरयो निजः
त्रिशामा सामगः साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणं सुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीधः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकरः श्रेयः श्रीमन्लोकत्रयाश्रयः स्वक्ष स्वंग सतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः उदीर्ण सर्वतश्चक्षुरनि शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोक शोकनाशनः अर्चिस्मान अर्चितः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमिन्यः वीर सूरि सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः कामदेवः कामपाल कामिकान्त कृतागमः अनिर्देश वपुर्विष्णु वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तवस्प्रियस्तोत्रं स्तुतिस्तोतारणः प्रिय पूर्णपुरयिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वसुदेवो वसुर्वसु मनाहवि सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेवः सर्वासुर्निलयो नलः दर्पः दर्पदो दप्तो दुर्धरोथा पराजितः त्रिविश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त सतमूर्ति सताननः एकोनेकः सवस्तः किं यतत्पदमनुत्तम लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चंदनागदी वीराविषम शून्यो धृता शिरश्चलश्चल अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्य सत्यमेधा धराधरः तेजो वृषो द्युतिधर सर्वशस्त्रभूताम्बरः प्रग्रहो निग्रहो व्यग्रो नेकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंग स्तुतं स्तुतन्तु वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदो रत्नाभ सुलोचनः अर्कोवाच सनः शृंगी जयंत सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्वभागीश्वरेश्वर महाहर्दो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्य पावनो नीलः अमृतांशोद्मृतवपुः सर्वज्ञ सर्वतोमुख सुलभ सुव्रत सिद्ध शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरो स्वत्थश्चाणुरान्ध्र निषूदनः सहस्रार्ची सप्तजीव सप्तेधा सप्तवाहन अमूर्तिरनुघोचिन्त्यो भयकृद्भयनाशनः अणुबृहत्कृशः स्थूलो गुणभ्रून्निर्गुणो महान् अद्युतः स्वद्युतः स्वास्थ्य प्राग्वंशो वंशवर्धन भारवृत्कथितो योगी योगी स सर्वकामदः आश्रम श्रवण साम सुपर्णो वायुवाहन धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियर्होऽहं प्रियकृत् प्रतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिः हुतभुग्विभुः रविर्विरोचनः सूर्यस्तविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नेकजोग्रजः अनिर्वीणः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनः तमः कपिलः कपिरव्ययः स्वस्ति कृस्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोध्रः कुण्डली चक्री विक्रमिर्जितशासनः शब्दातिक् शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो विद्भय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः विरहारक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्त श्रीजितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादि भूर्भुवो लक्ष्मीर्सुरी सुवीरो रुचिरांगदः जनो जन्म जन्मादि भीमो भीम पराक्रम आधार नीलयो धाता पुष्पहास प्रजागरो ऊर्ध्वग सत्पथाचार प्राणद प्रणव प्रणः अप्रमाणं प्राणनीलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्म जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञवृद्यज्ञकृद्यग्नि यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नादेव च आत्मयोनि स्वयं जातो वैखानसो
सामगायन देवकीनन्दनः स्रष्टाक्षितिशः पापनाशनः शङ्खभ्रूनन्दकी चक्री सारङ्ग धन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नम इति वनमाली गदी साङ्खी सङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुवासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति उत्तरन्यास करन्यास ॐ विश्वं विष्णुर्वषट्कार इति अंगुष्ठाभ्यां नमः ॐ मृषान्त भवभानु इति तर्जनीभ्यां नमः ॐ ब्रह्मण्यो ब्रह्मकृत् ब्रह्म इति मध्यमाभ्यां नमः ॐ सुवर्णबिन्दुरक्षोभ्य इति अनामिकाभ्यां नमः ॐ निमिषो निमिषस्रग्वी इति कनिष्ठिकाभ्यां नमः ॐ रथाङ्गपाणिरक्षोभ्यः इति करतलकरपृष्ठाभ्यां नमः अङ्गन्यासः ॐ विश्वं विष्णुर्वषट्कार इति ज्ञानाय हृदयाय नमः ॐ अमृतान्सुद्भवो इति ऐश्वर्याय शीर्षे स्वाहा ॐ ब्रह्मण्यो ब्रह्मकृत् ब्रह्म इति शक्ते शिखाय वषट् ॐ सुवर्णबिन्दुरक्षोभ्य इति बलाय कवचाय हुं ॐ निमिषो निमिषस्रग्वी इति नेत्रत्राय वषट् ॐ रथाङ्गपाणिरक्षोभ्य इति वीर्याय अस्त्राय फट् ॐ सर्वप्राणद ॐ नम इति ॐ विष्णुसहस्रनामस्तोत्रमुत्तरपीठिकाः श्रीभीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यस्यापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्योधनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् यात् धर्म अर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी चार्थ चाप्नुयात् प्रजा भक्तिमान भक्तिमान यसदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नम् एतत् प्रकीर्तयेत् यः प्राप्नोति विपुलं याति प्राधान्य ज्ञाति प्राधान्यमेव च अचलं श्रियमाप्नोति श्रेय प्राप्नोतिमुत्तमं न वयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो धृतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्नापदः दुर्गाणतीतरत्यासु पुरुषः पुरुषोत्तमं स्वन्नाम सहस्रेण नित्यं भक्ति समन्वित वासुदेवाश्रयो मर्त्यो वासुदेव परायण सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इवं स्तवमधीयान श्रद्धा भक्ति समन्वितः युजेतात्मा सुखद शान्ति श्रीधुति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्य न लोभो न शुभामतिः भवन्ति कृत्पुण्यानां भक्तानां पुरुषोत्तमे द्योषचन्द्रार्कनक्षत्रं खन्दिशो भूर्महोदधि वासुदेवस्य वीर्येण विद्युतानि महात्मनः ससुरासुरगन्धर्वशयक्षोरगराक्षसं जगद्वर्षे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्वं तेजो बलं द्युतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रथमं परिकल्पितः आचार प्रभुवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेद जगन्नारायणोद्भवं योगो ज्ञान तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वजनार्दनात् एको विष्णुर्महद्भुतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णुव्यासेन कीर्तितं पठेदिच्छेत् पुरुषः श्रेय प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवम् ॐ नम इति अर्जुन उवाच पद्मपत्रविशालाक्षं पद्मनाभसुरोत्तमं भक्तानामनुरक्तानां ताताभव जनार्दनं श्रीभगवान् उवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एवं न संशय ॐ नम इति व्यास उवाच वासनाद्वासुदेवस्य वासितं ते जगत्त्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति पार्वत्यु उवाच केनोपायेन लघुना विष्णुर्नाम सहस्रकं पठत्ते पंडिते नित्यं स्तोत्रमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम नाम वरानने ॐ नमः इति ब्रह्मोवाच नमोऽस्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ॐ नमः इति संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवान् उवाच अनन्याश्रित
श्रीनन्तयन्तो माते यज्जनां पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहामि अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याश्चिन्तयन्तो मां ते ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ता विशेषणा शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमाना संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् यत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्य सकलं परस्मै नारायणाय इति समर्पयामि इति श्रीमन्महाभारते सहस्रिकायां संहितायां वैयासिक्यामानुशासनिके पर्वणे अन्ते अनुशासनी पर्वणे मोक्षधर्मे भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रं नाम 49+शततमोऽध्यायः श्रीविष्णुसहस्रनामस्तोत्रम् अर्पणमस्तु श्री